नायिकाष्टकम् एकदन्तं एकदन्तं महाकार्यं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनदनं नागयज्ञोपवीदिनं बालेन्दुसकलामौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् चित्ररत्नाविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्मचामरभूषितं आशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषिकोत्रममारुह्य देवासुरमहावे योद्युकामं महावीर्यं वन्देऽहं गणनायकं सर्वविष्णुहरं देवं सर्वविष्णुविवर्जितं सर्वसिद्धिप्रदाकारं वन्देऽहं गणनायकम् सरस्वती प्रार्थना नमस्ते नमस्ते शारदा देवी काश्मीरपुरवासिनी त्वामहं प्रार्थने नित्यं विद्यादानं च देहि मे शिवप्रार्थना वन्दे शम्भुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशान्तवग्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं शारदा स्वप्मा भूमाता समुद्र చెప్పలేదు శాంతాకర్ విష్ణుమూర్తి ప్రార్థన శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాకారం గగనశత్రుజం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగి విజ్ఞానగమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథం. అంతేనా?